नवग्रह सूर्य मंत्र जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरं जपा कुसुम सांकाश्यम
काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिणी दिवाकरं जपाकुसुम सांकाश्यं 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 काश्यपेयं महाधुतिं
तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोषिमि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं
प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं प्राणतोऽस्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिम् तमोसिरिं सर्वपापहरणं
प्राणतोष्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरम् जपाकुसुम साङ्काश्यं काश्यपेयं महाधुतिं तमोसिरिं सर्वपापहरणं प्राणतोष्मि दिवाकरम्